దేవి రావమ్మా మా పూజలందుకోవమ్మా మా ఇంటి వేల్పు నీవమ్మా నా కల్పవల్లి రావమ్మా మనసార దీవి నీవమ్మా మమ్మేలు తల్లి రావమ్మా మనసార దీవి నీవమ్మా మమ్మేలు తల్లి రావమ్మా వరలక్ష్మి దేవి రావమ్మా
सहस्रनामस्तोत्रम् ध्यानम् अरुणाम् करुणाम् तरङ्गिताक्षी धृतपाशाङ्कुशपुष्पबाणचापाम् अणिमादिभिरावृताम् मयूखैः अहमित्येव विभावये भवानी ध्याये पद्मासनस्ताम् विकसितवदनाम् पद्मपत्रायताक्षीम् हेमाभाम् पीतवस्त्राम् करकलितलसद्देम पद्माम् वरागीम् सर्वालङ्कारयुक्ताम् सततमभयदाम् भक्तनम्राम् भवानी श्रीविद्याम् शान्तमूर्तिम् सकलसुरनुताम् सर्वसम्पत्प्रदात्री ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः। श्रीमाता श्रीमहाराज्ञी श्रीमत्सिंहासनेश्वरी चिदग्निकुण्डसम्भूता देवकार्यसमुद्यता उद्यद्भानुसहस्राभा चतुर्बाहुसमन्विता रागस्वरूपपाषाढ्या क्रोधाकाराङ्कुशोज्ज्वला मनोरूपेक्षुकोदण्डा पञ्चतन्मात्रसायका निजारुणप्रभापूरमध्यब्रह्माण्डमण्डला चम्पकाशोकपुन्नागसौगन्धिकलसत्कचा कुरुविन्दमणिश्रेणी कनत्कोटीरमण्डिता अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता मुखचन्द्रकलङ्काभमृगनाभिविशेषका वदनस्मरमाङ्गल्य गृहतोरणचिल्लिका वक्त्रलक्ष्मी परीवाह चलन्मीनाभलोचना नवचम्पकपुष्पाभनासा दण्डविराजिता ताराकान्तितिरस्कारि नासाभरणभासुरा कदम्बमञ्जरी ఏరంబాయమం స్కందపూర్వజానమం సర్వసిద్ధిప్రదాయికాయ నమః శ్రీ మహాగణాధిపత్యవతాప్రియ నమః నానావిధ పత్రపరిమళ పుష్పాక్షత పూజాం సమర్పయామి. నమస్కారం తీసుకునే ధూపం రెండు అగరవత్తులు చేసి ధూపం वनस्पतिर्भवेद्दिव्ये नानाग्रन्थेऽर्थदय्यतः आज्ञरे यत्सर्वदेवानां ज्ञानविग्रह सर्ववेदान्तसंवेद्य सच्चानन्दस्वरूपिणी रूपामुद्राचितालीला क्लुप्तब्रह्माण्डमण्डला अदृश्यादृश्यरहिता विद्या त्रिवेदवर्जिता योगिनी योगदा योग्या योगानन्दा युगन्धरा इच्छाशक्ति ज्ञानशक्ति क्रियाशक्ति स्वरूपिणी सर्वाधारा सुप्रतिष्ठा सदसद्रूपदायिनी अष्टमुखी रदावेत्री लोकयात्रा निदायिनी एकाकिनी भूमरूपा निर्वैता द्वैतवर्जिता अन्नदा वसुधा वृद्धा ब्रह्मज्ञैकस्वरूपिणी ब्रोधी ब्रह्मणि ब्रह्मी ब्रह्मानन्दा बलिप्रिया भाषारूपा बृहत्सेना भावा भावविवर्जिता सुखाराज्य सुभकरी शोभना सुलभागतिः राजराजेश्वरी राजदायिनी Like, share and subscribe. Don't forget to on bell icon. Thank you for watching. By Godari Brothers.